वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य कृण्मेजन्तः इति सूत्रमधिकृत्य मया अध्याप्यते। भवतां सौकर्याय अस्मिन् पाठे ये मुख्याः अंशाः भवन्ति तान् अधिकृत्य संग्रहेण वदामि। प्रथमतः सूत्रस्य सिद्धान्तकौमुदीरीत्या अर्थः वर्ण्यते। अनन्तरं कुरुद् यो मकारान्तः कृदन्तं यन्मकारान्तम् इति अर्थद्वयं विकल्प्यते। तत्र प्रथमपक्षेपि दोषः उच्यते, द्वितीयपक्षेपि दोषः उच्यते। यथेच्छसि तथास्तु इति भाष्यं प्रवृत्तञ्च वर्तते। कृण्मेजन्तश्च अनिकारोकार प्रकृतिः अनन्यप्रकृतिरिति वा इति वार्तिकद्वयम् आरब्धम्। न वा सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषा उक्ता। सन्निपातपरिभाषायाः यानि प्रयोजनानि ग्रामणिकुलमित्यादीनि तानि अन्यथा सिद्धानि इत्यपि प्रतिपादितम्। शतानि सहस्राणि इत्यादीनि इमानि तर्हि प्रयोजनानि इत्युक्तं भाष्ये। अनन्तरं सन्निपातपरिभाषा यद्यङ्गीक्रियते तर्हि दाक्षिः क्रापयति इत्यादौ दोषः भवति इत्यपि प्रतिपाद्यते। तस्मात् नार्थो अनया परिभाषया इत्युक्तम्। इयं परिभाषा नाङ्गीकर्तव्या इति। अन्ततः सन्निपातपरिभाषा अवश्यमाश्रयणीया प्रतिविधेयं दोषेषु इत्युक्तम्। तस्मात् कृण्मेजन्तः इति यथान्यास एव कर्तुं शक्यते इति प्रतिपादितम्। इदानीम् उपोद्घातः मया उच्यते। सूत्रस्य अर्थः सिद्धान्तकौमुदीरीत्या भवतां सौकर्याय संग्रहेण मया उच्यते। कृत् मेजन्तः इति पदच्छेदः मान्तः एजन्तश्च यत्कृत् तदन्तम् अव्ययं भवति इति सूत्रस्य अर्थः। स्मारं स्मारम् इति मान्तस्य, जीवसे पिबध्यै इति एजन्तस्य च उदाहरणम्। अनन्तरं कृण्मेजन्तः इत्यत्र कथं वा अर्थः वक्तव्यः इति भाष्ये कश्चन विचारः प्रवृत्तः। कृद् यो मकारान्तः इति वा कृदन्तं यन्मकारान्तम् इति वा अर्थः। प्रथमपक्षे कृत् यो मकारान्तः तदन्तम् अव्ययं भवति इत्यर्थः। कृदन्तं यन्मकारान्तं तदव्ययं भवति इति द्वितीयकल्पस्य अर्थः। प्रथमकल्पे कृत् यो मकारान्तः इति प्रथमकल्पे कारयाञ्चकार हारयाञ्चकार इत्यादौ कारयां हारयाम् इत्यनयोः मकारान्तत्वमस्ति, परन्तु अयं मकारान्तः कृत् न भवति, तत्र लिट् कृत् भवति। अतः तत्र अव्याप्तिः इत्युक्तम्। एवं कृदन्तं यन्मकारान्तम् इति कल्पे यद्यपि कारयाञ्चकार इत्यत्र हारयाञ्चकार इत्यत्र च दोषः वार्यते, परन्तु प्रथमौ प्रथमः इत्यादौ कृदन्तं
मकारान्तं भवति इति कृत्वा यतः तत्र कुरुत्तु क्विप्रत्ययः सर्वलोपी प्रत्ययः कुरतः इति भवद्भिः भावनीयम्। एवञ्च कृदन्तं मकारान्तं वर्तते इति कृत्वा तत्र अव्ययसंज्ञापत्तिः दोषः अतिव्याप्तिः। अतः पक्षद्वयेपि दोषं प्रदर्श्य भाष्यकारैः इदमुक्तं यथेच्छसि तथास्तु इति। तत्र दोषवारणप्रकारः तस्य अंशस्य अध्यापनसन्दर्भे मया अवश्यम् उच्यते। अनन्तरं कृण्मेजन्तश्च अनिकारोकारप्रकृतिः इति वार्तिकम् अनन्यप्रकृतिः इति वा इति वार्तिकञ्च आरब्धम्। आधये आधेः कुम्भकारेभ्यः इत्यादौ अव्ययसंज्ञावारणाय। अनन्तरं तत्र अव्ययसंज्ञावारणाय अयं न्यासः नैव कर्तव्यः, सन्निपातपरिभाषा एव तत्र दोषः वार्यते इत्यपि प्रतिपादितं। न वा सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति। अनन्तरं यानि सन्निपातपरिभाषायाः प्रयोजनानि ग्रामणिकुलम् इत्यादीनि तानि अन्यथा सिद्धानि इति प्रथमतः प्रतिपादितम्। अनन्तरम् इमानि तर्हि प्रयोजनानि शतानि सहस्राणि इति प्रतिपादितम्। अनन्तरं सन्निपातपरिभाषा यद्यङ्गीक्रियते तर्हि केचन दोषाः भवन्ति, दाक्षिः क्रापयति इत्यादौ इत्यपि प्रतिपादितम्। तस्मान्नार्धो अनया परिभाषया इति इयं परिभाषा नाङ्गीकर्तव्या इत्युक्तम्। अन्ततः सन्निपातपरिभाषा अवश्यमाश्रयणीया, प्रतिविधेयं दोषेषु इत्युक्तं। तस्मात् कृण्मेजन्तः इति यथान्यास एव कर्तुं शक्यते इति सिद्धान्तः अन्ते प्रतिपादितः। इदानीं कृण्मेजन्तः इति सूत्रस्य अर्थः उदाहरणञ्च मया प्रतिपाद्यते। कृत् मेजन्तः इति पदच्छेदः मुच एच् च मेचौ, मेचौ अन्ते यस्य सः मेजन्तः, केवलस्य कृत्प्रत्ययस्य प्रयोगानर्हत्वात् संज्ञाविधावपि तदन्तविधिः वर्तते इति। अर्थात् संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा नात्र प्रवर्तते इति। स्वरादिनिपातमव्ययमिति सूत्रात् अव्ययमित्यनुवर्तते। कृद्योमान्तः एजन्तश्च तदन्तम् अव्ययं स्यादिति सूत्रस्य अर्थः। स्मारं स्मारम् अत्र स्मृधातोः नमुल् प्रत्ययः अम् इति, स च मकारान्तकृत्प्रत्ययः। आभीक्ष्ण्ये नमुल् इति, आभीक्ष्ण्ये अर्थे नमुल् प्रत्ययः इति कृत्वा तत्र द्विः प्रयोगः स्मारं स्मारम् इति। तत्र मकारान्त कृत्प्रत्ययः अस्ति इति कृत्वा अव्ययसंज्ञा भवति। एवमेव जीवसे इत्यत्र असे प्रत्ययः कृत्, पिबध्यै इत्यत्र शध्यै प्रत्ययः कृत्। असे इत्यत्र एकारान्तः, शध्यै इत्यत्र ऐकारान्तः। एवञ्च जीवसे पिबध्यै इत्यत्रापि अनेन कृण्मेजन्तः इति सूत्रेण अव्ययसंज्ञा प्रवर्तते। अस्य सूत्रस्य आरम्भे भाष्यम् एवं रीत्या प्रवृत्तं वर्तते। कथमिदं विज्ञायते कृद्यो मकारान्तः इति आहोस्वित् कृदन्तं यन्मकारान्तमिति। अत्र कृद्यो मकारान्तः तादृश कृदन्तम् अव्ययं स्यात् इति प्रथमपक्षः। मेजन्तग्रहणेन पूर्वं कृद् विशेष्यते, पश्चात् कृता तदन्तविधिः भवति। कृदन्तं यन्मकारान्तं तदव्ययं स्यादिति द्वितीयपक्षः। पूर्वं कृता तदन्तविधिः कृदन्तमिति, पश्चात् कृदन्तं मेजन्तग्रहणेन विशेष्यते। अयि भोः, संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा वर्तते,
कथं वा अत्र तदन्तविधिः कृदन्तम् इत्यर्थः कथं वा लभ्यते इत्युक्तौ इदं समाधानं प्रयोजनं सर्वनामाव्ययसंज्ञायाम् इति वार्तिकेन अत्र तदन्तविधिः अथवा अव्ययमिति अन्वर्थसंज्ञाश्रयणाद्वा अत्र तदन्तविधिः प्रवर्तते, संज्ञाविधाविति प्रतिषेधः न प्रवर्तते इति मन्तव्यम्। इदानीं कृद्यो मकारान्तः इति प्रथमपक्षे कारयाञ्चकार हारयाञ्चकार इत्यादौ अव्याप्तिः दोषः। तत्र कारयां हारयाम् इत्यादेः यद्यपि मकारान्तत्वम् अस्ति परन्तु कृत् मकारान्तः न भवति। तत्र लिट् लकारः कृत् प्रत्ययः। यः मकारान्तः सः न कृत्, यः कृत् लिट् स च मान्तो न भवति। एवं द्वितीयपक्षे कृदन्तं यन्मकारान्तं तदव्ययं स्यात् इति द्वितीयपक्षे प्रतामौ प्रतामः इत्यत्रापि अव्ययसंज्ञा प्राप्नोति। तत्र विप्रत्यये लुप्ते सति प्रत्ययलक्षणेन कृदन्तं प्रताम शब्दः भवति। एवं श्रुत्या च मकारान्तोऽपि भवति। एवञ्च प्रताम शब्दस्य अव्ययसंज्ञायां प्रतामौ प्रतामः इत्यत्र अव्ययादाप्सुपः इति सूत्रेण सुपः लुक् प्राप्नोति। अतः पक्षद्वयेपि दोषः वर्तते। अत्र भाष्यकारैः एवम् उक्तं यथेच्छसि तथास्तु इति। प्रथमपक्ष एव अस्तु। कृद्यो मकारान्तः इति प्रथमपक्षेपि न दोषः। किमुक्तं भवद्भिः? कारयाञ्चकार हारयाञ्चकार इत्यादौ कारयामित्यस्य हारयामित्यस्य च अव्ययसंज्ञा न प्राप्नोति इति किल भवद्भिरुक्तं? मास्तु अव्ययसंज्ञा। अयि भोः, अव्ययसंज्ञायाः अभावपक्षे कथं अव्ययादाप्सुपः इति सूत्रेण तस्मात् कृतस्य सुपः कथं लुक् भवति इत्युक्तौ इदं समाधानम् अव्ययादाप्सुपः इति सुब्लुक् मास्तु आमः इत्यनेनैव सुपः लुक् भवति। अयि भोः, आमः इत्यनेन लिटः लुक् भवति, सुपः कथं लुक् भवति इत्युक्तौ आमः इति सूत्रे लिग्रहणं निवर्तिष्यते। आमः परस्य यस्य कस्यापि प्रत्ययस्य अर्थात् प्रत्ययमात्रस्य लुक् भवति। कथम् अयं विषयः ज्ञायते इत्युक्तौ कृञ्चानुप्रयुज्यते लिटि इति सूत्रेण आमन्तात् लिट्परक कृञ्धातोः अनुप्रयोगः विधीयते। अनुप्र शब्दबलेन आमन्तात् अव्यवधानेन अनुप्रयोग विधायकम् इदं कृञ्चानुप्रयुज्यते लिटि इति सूत्रम् इति अस्माभिः मन्तव्यम्। अव्यवधानम् आमन्तात् अव्यवधानं कदा भवति? आमन्तात् प्रत्ययमात्रस्य लुकि कृते एव। अतः आमः इति सूत्रेण प्रत्ययमात्रस्य लुक् भवति इति लिटः लुक् भवति, सुपोपि लुक् भवति इति न कोऽपि दोषः। प्रथमपक्षेपि न कोऽपि दोषः इत्यागतम्। अथवा पुनरस्तु कृदन्तं यन्मान्तम् इत्युक्तं भाष्ये। कृदन्तं यन्मान्तम् इति द्वितीयपक्षेपि न दोषः। अयि भोः, प्रतामौ प्रतामः इत्यत्र अव्ययसंज्ञा प्राप्नुयात् इत्युक्तौ न दोषः। तत्र प्रत्ययलक्षणेन अव्ययसंज्ञा न भवति इति इदानीं ज्ञाप्यते। तत्र प्रतामौ प्रतामः इत्यत्र क्विपः लुकि लुकि इत्युक्तौ क्विप्रत्ययः सर्वलोपी न किञ्चिदपि शिष्यते तत्र। अतः क्विपः लोपे
तत्र प्रत्ययलक्षणेन क्विबन्तत्वं कृदन्तत्वं वक्तव्यं, परन्तु स्वरादिषु स्वरादिनिपातम् अव्ययमिति सूत्रे स्वरादिषु प्रसान्न शब्दः पठ्यते। तत्र प्रत्ययलक्षणेन क्विबन्तत्वात् कृन्मेजन्तः इति सूत्रेणेव अव्ययसंज्ञायां सिद्धायां कुतः प्रशान शब्दस्य पाठः तत्र कर्तव्यः स्वरादिषु? अतः स्वरादिषु प्रशान शब्द पाठेन इदं ज्ञाप्यते, स्वरादिषु पाठेन स्वरादिषु प्रशान शब्द पाठेन इदं ज्ञाप्यते, न प्रत्ययलक्षणेन अव्ययसंज्ञा भवति इति। तत्र इदमपि वक्तव्यं, प्रशान शब्दः नकारान्तः कथं मकारान्तः इति भवन्तः पृच्छेयुः। तत्र इदं समाधानं, तत्र मोनो धातोः इति नत्वस्य असिद्धत्वात् अव्ययत्वं सिद्ध्यति इति। एवञ्च प्रतामौ प्रतामः इत्यत्र प्रत्ययलक्षणेन क्विबन्तत्वमादाय अव्ययसंज्ञापत्तिः नास्ति, अतः द्वितीयपक्षेऽपि न कोऽपि दोषः। कृन्मेजन्तश्च अनिकारोकार प्रकृतिः इति न्यासः कर्तव्यः। आधये आधेः इत्यादौ आधेये आधे ङस् इत्यवस्थायाम् आधे इत्यस्य अव्ययसंज्ञावारणाय अनिकारोकार प्रकृतिः इति वक्तव्यम्। अत्र आङ्पूर्वक धातोः उपसर्गे घोः किः इति किप्रत्ययः आधि शब्दः निष्पन्नः। आधि शब्दात् ङे प्रत्यये ङस् प्रत्यये च शेषो घ्यसखि सूत्रेण घिसंज्ञायां घेर्ङिति सूत्रेण गुणे आधे इति रूपं सम्पन्नम्। अत्र एकारस्य कृतः सत्वात् कृन्मेजन्तः इति सूत्रेण अव्ययसंज्ञा प्राप्नोति। अव्ययसंज्ञायाञ्च अव्ययादाप्सुपः इति सूत्रेण सुपः लुगापत्तिः दोषः। अनिकारोकार प्रकृतिः एच् अव्ययसंज्ञकः भवति इत्युक्तौ न दोषः। अत्र एकारस्य इकारः प्रकृतिः, इकार प्रकृतिरेव अयम् एकारः, अतः अत्र अव्ययसंज्ञा न प्रवर्तते। आधये आधेः इत्यत्र अव्ययसंज्ञा वारणाय परिहारान्तरमुच्यते वार्तिककारैः अनन्यप्रकृतिरिति वा इति। अनन्यप्रकृतिः इति अविद्यमाना अन्यप्रकृतिः यस्य सः अनन्यप्रकृतिः। आधे इत्यत्र एकारस्य अन्यप्रकृतिः इकारो वर्तते इति न तत्र अव्ययसंज्ञा। जीवसे पिबध्ये इत्यादौ तु अनन्यप्रकृतिः एच् इति कृत्वा अव्ययसंज्ञा तत्र प्रवर्तते। अत्र अनिकारोकार प्रकृतिः इति एकः पक्षः, अनन्यप्रकृतिः इति अन्यः पक्षः। अनयोः अनन्यप्रकृतिरित्येव ज्यायः इति भाष्यकारैः उक्तम्। तेन कुम्भकारेभ्यः इत्यत्रापि अव्ययसंज्ञा वार्यते। पश्यन्तु, कुम्भकाराभ्यस् इति स्थिते बहुवचने झल्येति सूत्रेण यत्वं कृतं कुम्भकारेभ्यस् इति। तत्र कुम्भकार इत्यत्र अन्ते विद्यमानः अकारः अण् प्रत्ययः कृत् प्रत्ययः, अकारः कृत् प्रत्ययः। एवञ्च तत्र एकारस्य कृतः सत्वात् अव्ययसंज्ञापत्तिः दोषः। प्रथमपक्षे अनिकारोकार प्रकृतिः इति प्रथमपक्षे अत्र अव्ययसंज्ञा न वार्यते, यतः अत्र एकारः इकारप्रकृतिरपि नास्ति, उकारप्रकृतिरपि नास्ति। अकारप्रकृतिः अयम् एकारः, अकारस्य एकारविधानात्। द्वितीयपक्षे तु
अनन्यप्रकृतिः इति द्वितीयपक्षे तु तत्र अव्ययसंज्ञा वार्यते। अन्यप्रकृतिरेव अयम् एकारः इति कृत्वा। एवञ्च इदमेव वचनं ज्यायः इति भाष्यकारैः उक्तम्। आधये आधेः कुम्भकारेभ्यः इत्यादौ अव्ययसंज्ञावारणाय सूत्रे अनन्यप्रकृतिः इति नैव वक्तव्यं। न वा सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इत्युक्तं भाष्ये। सन्निपातपरिभाषया अत्र सुब्लुक् वार्यते। एवं सुब्लुक् प्रयोजक अव्ययसंज्ञा च वार्यते इत्याशयः। भोः पश्यन्तु, आधि ये आधि ङस् इत्यवस्थायाम् एवं कुम्भकाराभ्यस् इत्यवस्थायाञ्च सुपं विभक्तिं निमित्तीकृत्य जातः एकारः अव्ययसंज्ञा सम्पादनद्वारा सुब्लुकः निमित्तं न भवति। अवश्यं एषा परिभाषा अर्थात् सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषा अवश्यम् आश्रयणीया अन्यप्रयोजनार्थम्। इदानीं सन्निपातपरिभाषायाः यानि प्रयोजनानि उच्यन्ते तानि अन्यथा सिद्धानि इति प्रतिपाद्यते। तत्र प्रथमतः प्रयोजनं ह्रस्वत्वं तुग्विधेः ग्रामणिकुलम् इति वार्तिकमारब्धम्। ग्रामणी शब्दः ग्रामं नयतीत्यर्थे द्विप्रत्यये निष्पन्नः। ग्रामण्यः कुलम् इत्यर्थे ग्रामणी कुला इति स्थिते इको ह्रस्वो ङो गालवस्य इति सूत्रेण तत्र ह्रस्वे ग्रामणि कुला इति जाते। इदानीं प्रत्ययलक्षणेन पित्संज्ञकस्य क्विपः सद्भावात् ह्रस्वस्य पितिकृतितुकु इति सूत्रेण तुगागमः कुतो न भवति इत्युक्तौ इदं समाधानं पूर्वोत्तरपदसन्निपातनिमित्तं ह्रस्वत्वं तुकः न निमित्तं। सन्निपातपरिभाषया अत्र तुगागमः न भवति। तुगागमे सति पूर्वोत्तरपदसन्निपातस्य विघातः भवति इति। परन्तु सन्निपातपरिभाषायाः इदं प्रयोजनं नास्ति। तत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गे तुगागमे कर्तव्ये बहिरङ्गः ह्रस्वः असिद्धः। ह्रस्वस्य असिद्धत्वे च तत्र दीर्घस्यैव सत्वात् तुगागमः न भवति। अतः सन्निपातपरिभाषायाः इदं प्रयोजनं भवितुं नार्हति। नलोपो वृत्रहभिः इति द्वितीयं प्रयोजनं सन्निपातपरिभाषायाः उक्तम्। अत्र वृत्रहन् भिस् इत्यवस्थायां स्वादिश्वसर्वनामस्थाने इति सूत्रेण वृत्रहन् इत्यस्य पदसंज्ञायां नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नलोपे वृत्रः भिस् इति जाते। अत्रापि ह्रस्वस्य पितिकृतितुकु इति सूत्रेण तुगागमः प्राप्नोति। सन्निपातपरिभाषया च वार्यते। यतः भिस् प्रत्ययं निमित्तीकृत्य जातः अयं नलोपः पदसंज्ञा सम्पादनद्वारा। एवञ्च अयं ह्रस्वः तुगागमस्य निमित्तं न भवति। यतः तुगागमे सति भिस् प्रत्ययस्य प्रकृतेश्च सन्निपातस्य विघातसद्भावात्। अतः सन्निपातपरिभाषया अत्र तुक् वार्यते इत्युक्तम्। अत्रापि इदं प्रयोजनं नास्ति। असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया तुगागमे कर्तव्ये बहिरङ्गः नलोपः
असिद्धः असिद्धः न लोपः इति कृत्वा तत्रापि तुगागमस्य प्राप्तिः नास्ति। उदुभदत्वम् अकित्वस्य निकुचिते इति अपरं वार्तिकं सन्निपातपरिभाषायाः प्रयोजनप्रदर्शनपरं वार्तिकम् आरब्धं भाष्ये। नि कुञ्च इ ता इत्यवस्थायां तत्र तप्रत्ययं कितं निमित्तीकृत्य अनिदितां हलोपधायाः किङिति इति सूत्रेण उपधाभूतस्य नकारस्य लोपे निकुच् इ ता इति जाते इदानीम् उदुपधत्वम् आधारीकृत्य उदुपधाति सूत्रेण अकित्वं प्राप्नोति तप्रत्ययस्य। सन्निपातपरिभाषया तु वार्यते कितं प्रत्ययं निमित्तीकृत्य जातः न लोपः उदुपधत्वसम्पादनद्वारा अकित्वस्य निमित्तं न भवति इति। वस्तुतः अकित्वेपि न दोषः सन्निपातपरिभाषायाः इदं प्रयोजनं नास्ति। कुतः अकित्वमस्तु तर्हि किं स्यात् गुणः स्यात् इति भवद्भिरुच्यते। न धातुलोप आर्धधातुके इति सूत्रेण गुणप्रतिषेधो भविष्यति। नाभावो ययि दीर्घत्वस्य अमुना इति वार्तिकेन अमुना इति रूपसिद्धिः परिभाषायाः प्रयोजनम् उक्तम्। अमुना इति स्थिते सुपिचेति दीर्घे कर्तव्ये मुभावस्य असिद्धत्वात् दीर्घः प्राप्नोति अमूना इति स्यादिति। परिभाषायाम् अंगीकृतायाम् उकार सन्निपात निमित्तस्तु नाभावः दीर्घत्वस्य अनिमित्तम् इति। परन्तु नेदं प्रयोजनं नमुने इति सूत्रस्थाने नमुटादेशे इति सूत्रन्यासः क्रियते। टायाः आदेशः नाभावः भवति, टायाम् आदेशः सुपिचेति दीर्घः भवति। अतः अत्रापि न कोऽपि दोषः, परिभाषा नैव अङ्गीकर्तव्या। सन्निपातपरिभाषायाः अपरं प्रयोजनम् आत्वं कित्वस्योपादास्ता इत्युक्तं वार्तिकारेण। उपादास्ता इत्यत्र दीङ् धातोः मीनाति मिनोति इत्यादि सूत्रेण अशित् एच् निमित्तं प्रत्ययं निमित्तीकृत्य अर्थात् प्रकृते सिचं निमित्तीकृत्य आत्वं जातं। स्थाघ्वोरिच्चा इति सूत्रेण आत्वानन्तरं घुसौज्ञायां धातोः इत्वं सिचः कित्वं च प्राप्नोति। परन्तु सन्निपातपरिभाषया वार्यते अकितं प्रत्ययं निमित्तीकृत्य जातम् आत्वं घुसौज्ञा संपादनद्वारा कित्वस्य निमित्तं न भवति इति। परन्तु इदमपि न प्रयोजनं दीङ्गः प्रतिषेधः स्थाघ्वोरित्वे इति दाधाघ्वदापि सूत्रे उक्तं भाष्ये। अतः अत्र घुसौञ्यैव नास्ति, अतः स्थाघ्वोरिच्चा इति सूत्रस्य प्रवृत्तिरेव नास्ति। अपरं प्रयोजनं तिस्रु चतस्रु ङीद्विधेः इति। तिस्रः तिष्ठन्ति चतस्रः तिष्ठन्ति इत्यादौ तिस्रु चतस्रु आदेशानन्तरं स्त्रीलिंगे ऋन्नेभ्यो ङीपिति सूत्रेण ङी प्रत्ययः प्राप्नोति। सन्निपातपरिभाषया तु वार्यते यतः प्रत्ययं विभक्तिं निमित्तीकृत्य जातः तिस्रु चतस्रु आदेशौ अथवा तिस्रु आदेशः चतस्रु आदेशश्च प्रकृति प्रत्यययोः अव्यवधान विघातकस्य ङीपः निमित्तं न भवति इति। परन्तु इदमपि प्रयोजनं नास्ति। न तिस्रु चतस्रु इति ज्ञापकं भवति
तिसृ चतस्रु भावे कृते ङीप् न भवति इति। सन्निपातपरिभाषायाः अभावेपि अत्र दोषः नास्ति। न तिसृ चतस्रु इति सूत्रमेव ज्ञापकं, दीर्घनिषेधकं सूत्रमेव ज्ञापकं, तिसृ चतस्रु भावे कृते ङीप् न भवति इति। अन्यथा तिसृणां चतस्रूणाम् इत्यवस्थायां तत्र यदि ङीप् क्रियते तर्हि ङीपाव्यवधानेनैव तत्र तिसृ शब्दस्य चतस्रु शब्दस्य च आम्पर्कत्वाभावात् दीर्घाभावे सिद्धे तत्र दीर्घनिषेधविधानं व्यर्थं स्यात्। अतः तदेव ज्ञापकम् अत्र ङीप् न भवति इति। एवञ्च सन्निपातपरिभाषायाः इदमपि प्रयोजनं नास्ति। एतावत्पर्यन्तं सन्निपातपरिभाषायाः यानि प्रयोजनानि तानि अन्यथा सिद्धानि इत्युक्तम्। इमानि तर्हि प्रयोजनानि इति भाष्येण सन्निपातपरिभाषायाः अनन्यथा सिद्धानि प्रयोजनानि उच्यन्ते। शतानि सहस्राणि इत्यत्र षट्संज्ञावारणं लुग्वारणं प्रयोजनं। विभक्तिसन्निपातनिमित्तः नुमागमः षट्संज्ञा संपादनद्वारा विभक्तिलुकः षड्भ्यो लुक् इति विभक्तिलुकः निमित्तं न भवति। एवं शकटौ पद्धतौ इत्यत्र शकटी ङी पद्धति ङी इत्यवस्थायाम् अच्छघेः इति सूत्रेण अत्वे कृते अजाद्यतष्टाप् इति सूत्रेण टाप् प्राप्नोति। परन्तु विभक्तिसन्निपातकृतम् अत्वं यदि टापो निमित्तं स्यात् तर्हि आनन्तर्यं विहन्येत इति। एषा वुवोषा इषधातोः उषधातोश्च लिटि लघुपदगुणे येष् वोष् इति जाते इजादेश्च गुरुमतो नृचः इति सूत्रेण आम् प्राप्नोति। परन्तु सन्निपातपरिभाषया वार्यते आमिसति आमः इति सूत्रेण लिटः लुक् स्यादिति प्रकृतिप्रत्ययसन्निपातस्य विघातः स्यादिति तत्रापि सन्निपातपरिभाषया वारणं कृतम्। इमानि सन्निपातपरिभाषायाः प्रयोजनानि भवन्ति। इदानीं सन्निपातपरिभाषायां केचन दोषाः प्रदर्श्यन्ते। तस्य दोषो वर्णाश्रयः प्रत्ययो वर्णविचालस्य इति। तत्र दाक्षिः प्लाक्षिः इत्यादौ दक्षा इ प्लक्षा इ इत्यवस्थायां सन्निपातपरिभाषया यस्येति च इति सूत्रेण लोपः न प्राप्नोति। यदि प्रत्ययः सन्निपातलक्षणः न भवति इत्युच्यते तदा अंगसंज्ञा तर्हि लोपस्य अनिमित्तं स्यात्। सन्निपातपरिभाषायां द्वितीयः दोषः आत्वं पुग्विधेः क्रापयति इति। क्री धातोः णिचि वृद्धौ क्रै इ इत्यवस्थायां क्रीङ्जीनां नौ इति सूत्रेण आत्वे क्रा इ इत्यवस्थायां सन्निपातपरिभाषया इदमात्वं पुकः निमित्तं न स्यात्। यतः तत्र निचं निमित्तीकृत्य जातम् अथवा कृतम् आत्वं तयोः आनन्तर्य विघातकस्य पुगागमस्य निमित्तं न भवेत्। एवं पुक् ह्रस्वत्वस्य अदीदपतु इति। दाप् ई आ तु इत्यवस्थायाम् अर्थात् धाधातोः णिचि पुकि द्वित्वे वा
द्वित्वात् प्राग्वा च्लौ च्लिप्रत्ययस्य चङि दाप् इ आ तु इत्यवस्थायां नौचङि इति ह्रस्वो न स्यात्। तत्र णिच् प्रत्ययस्य दाधातोराकारस्य च सन्निपातनिमित्तः पुगागमः ह्रस्वस्य निमित्तं न स्यात्। तत्र पुगागमानन्तरं आकारस्य उपधात्व संपादनद्वारा अयं पुगागमः ह्रस्वस्य निमित्तं न भवति। ह्रस्वैः तत्सन्निपातस्य विघातः स्पष्ट एव। अतः सन्निपातपरिभाषायाम् अयम् अपरो दोषः। एवं त्यदाद्यकारष्टाब् विधेः इति तत्रापि या सा इत्यत्र विभक्ति सन्निपातं निमित्तीकृत्य जातम् अत्वं टापः निमित्तं न स्यात्। एवं सन्निपातपरिभाषायाः अपरो दोषः इड्विधिराकारलोपस्य पपिवान् इति वार्तिकम्। पपिवान् तस्थिवान् इत्यत्र वस्वेकाजाद्घसाम् इति सूत्रेण वसोः आकारान्तलक्षण इडागमे सः इडागमः आतोलोप इति च इति सूत्रेण आकारलोपं प्रति निमित्तं न स्यात्। अयं सन्निपातपरिभाषाङ्गीकारे दोषः। एवं सन्निपातपरिभाषाङ्गीकारे अपरः दोषः मतु विभक्त्युदात्तत्वं पूर्वनिघातस्य इति। मतुपः विभक्तेश्च उदात्तत्वं पूर्वनिघातस्य निमित्तं न भवति इति। अग्निमान् वायुमान् इत्यत्र ह्रस्वनुड्भ्यां मतुपु इति पूर्वम् उदात्तम् आश्रित्य क्रियमाणं मतुपः उदात्तत्वम् अनुदात्तं पदमेकवर्जमिति पूर्वनिघातस्य निमित्तं न स्यात्। एवं परमवाचा परमवाचे इत्यादौ अन्तोदात्तात् उत्तरपदात् इति विभक्त्युदात्तत्वं विधीयमानं पूर्वनिघातस्य निमित्तं न स्यात्। सन्निपातपरिभाषाङ्गीकारे अयमपि दोषः। सन्निपातपरिभाषाङ्गीकारे अयमपरः दोषः नदीहरस्वत्वं सम्बुद्धिलोपस्य इति। नदी कुमारी इत्यादौ अम्बार्धनद्योर्हरस्वः इति नदीहरस्वत्वम् एङ्ग्रस्वात् सम्बुद्धेः इति सम्बुद्धिलोपस्य निमित्तं न स्यात् इति। हल्ङ्यापितु लोपस्तु तत्र न भवति। तत्र दीर्घान्तत्वाभावात् दीर्घण्यन्तत्वाभावात्। एवञ्च अयमपि सन्निपातपरिभाषाङ्गीकारे दोषः। तस्मान्नार्थो अनया परिभाषया। सन्निपातपरिभाषायाम् एते दोषाः समाः भूयांसो वा तस्मात् सन्निपातपरिभाषा नाश्रयणीया। तथा च आधये आधेः कुम्भकारेभ्यः इत्यादौ कृण्मेजन्तः इति अव्ययसंज्ञावारणाय अनन्यप्रकृतिरिति अस्मिन् सूत्रे न्यासः कर्तव्य एव इति पूर्वपक्षे आगते सति समाधानम् उच्यते। स च न्यासः नैव कर्तव्यः न हि दोषाः सन्ति इति परिभाषा न कर्तव्या लक्षणं वा न प्रणेयम्। सन्निपातपरिभाषा अवश्यम् आश्रयणीया। अत्र भाष्ये एवम् उच्यते न हि भिक्षुकाः सन्ति इति स्थाल्यो नाधिश्रीयन्ते न च मृगाः सन्ति इति यवा नोप्यन्ते। दोषाः खल्वपि साकल्येन परिगणिताः प्रयोजनानाम् उदाहरणमात्रम् उक्तम्।
कुत इत्युक्तौ न हि दोषाणां लक्षणमस्ति। तस्मात् यानि एतस्याः परिभाषायाः प्रयोजनानि तदर्थम् एषा कर्तव्या प्रतिविधेयं दोषेषु। एवञ्च आधये आधेः कुम्भकारेभ्यः इत्यादौ सन्निपातपरिभाषयैव अव्ययसंज्ञा वार्यते। तत्र अव्ययसंज्ञा वारणार्थं कृण्मेजन्तः इति सूत्रे कृण्मेजन्तश्च अनिकारोकार प्रकृतिः इति वा अनन्यप्रकृतिरिति वा न्यासो नैव कर्तव्यः। कृण्मेजन्तः इति यथा सूत्रमेव अस्तु, कृण्मेजन्त इति न्यासेपि न कोऽपि दोषः।